Go ahead. नमस्काराः। वयं गङ्गागणस्य सदस्याः। अहं कामाक्षी एकाम्बरम् अस्मि। अहं रेवतीमूर्ति भगिनी, साम्बवी भगिनी च बालकृष्णस्य विषये एकां कथां वदामः। कृष्णाय नवनीतं बहु रोचते। सः प्रतिदिनं किमपि चेष्टां कृत्वा नवनीतं चोरयति। मित्रैः सह आनन्देन खादति च। एकदिने माता यशोदा बृहत् घटे दधि स्थापयित्वा मन्थनं करोति। नवनीतस्य उत्पत्तिं करोति। एतत् नवनीतम् अन्ये एक लघु घटे स्थापयित्वा चिन्तयति, कृष्णतः रक्षणं करणीयं किल। एतं घटं कुत्र स्थापयामि? उपरि स्थापयामि। तेन सह एकां घण्टामणिम् अपि बन्धनं करोति। यदा बालकृष्णः नवनीतस्य घटं गृहीतुं स्पर्शयति चेत् घण्टामणिं डिङ् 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 इति शब्दं करिष्यति। अतः इदानीं निश्चिन्तया अहं निद्रां करोमि इति। कृष्णः मित्रैः सह आगच्छति। नवनीतस्य सुगन्धः अस्ति। वयं सर्वे बालकाः नवनीतं खादामः। परन्तु नवनीतं कुत्र अस्ति? अत्र पश्यति नास्ति, तत्र पश्यति नास्ति, कुत्रापि नास्ति। कुत्र अस्ति? अहं दृष्टवान्, उपरि अस्ति इति वदति। मम माता बुद्धिमती अस्ति। स नवनीतस्य घटः उपरि स्थापयितवती। अहं कथम् उपरि गच्छामि? एकम् उपायं कुर्मः। पञ्चमित्राणि अधः भूमौ उपविशन्तु। तस्य उपरि 4 मित्राणि उपविशन्तु। तस्य उपरि 3 मित्राणि उपविशन्तु। उपरि मित्रद्वयम् उपविशन्तु। तथा कृष्णः शनैः शनैः एकं सोपानम् आरोहणं करोति। घटसमीपम् आगच्छति। तत्र सः किं पश्यति? घटेन सह एकं घण्टामपि पस्तस्ति। सः वदति, यदि अहं घण्टां स्पर्शयामि तदा मम माता घण्टायाः शब्दं शृणोति, मां गृहीतवती च। अतः कृष्णः घण्टायाः कृते सम्यक् प्रशंसा करोति। सः वदति, मणिमहोदय, भवान् सुन्दरः, उत्तमः। भवन्तः वाणी मधुरमस्ति। भवान् सर्वे देवालये निवसति। भवन्तं नमस्काराः। वयं बालकः बहु बुभुक्षाः सन्ति। किञ्चित् नवनीतं खादामः। भवान् अस्माभ्याम् एकं लघु सहायं करोति वा? मणिः पृच्छति, किं साहाय्यं? कृष्णः वदति, अहं यदा नवनीतस्य घटं स्वीकरोमि चेत् भवान् शब्दं न करणीयम्, अङ्गीकरोति वा इति पृच्छति। मणिः जानाति कृष्णः साक्षात् भगवान् एव, अतः सः तस्य वचनं स्वीकरोति। कृष्णः नवनीतघटं स्वीकृत्य शनैः शनैः अतः वितरति। मित्रैः आह्वयति, मित्राणि आगच्छन्तु, अत्र उपविशन्तु, इदानीं वयं नवनीतं खादामः इति वदति। मित्रेभ्यः सर्वेभ्यः नवनीतं ददाति। बालाः आनन्देन नवनीतं खादन्ति। यदा कृष्णः नवनीतं खादितुं मुखसमीपं नवनीतपूर्णहस्तम् आनयति, तदा घण्टामणि शब्दं करोति।
डिङ् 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 इति शब्दं करोति। माता यशोदा मणिना शब्दं श्रुत्वा क्रोधेन वेगेन आगच्छति। कृष्णं गृहीत्वा तं सम्यक् ताडयति। कृष्णः बहु रोदति। बालाः सर्वे बहिः धावन्ति। कृष्णः मणिं समीपं गत्वा हंसपूर्णनेत्राभ्यां पृच्छति, भवान् दुष्टः, भवान् असत्यं वदति, किमर्थं शब्दं कृतवान् इति वदति। मणिः वन्दनं कृत्वा वदति, अहं क्षमां प्रार्थयामि, अहं मम धर्मस्य पालनम् एव कृतवान्। किं धर्मः? मम ताडनं तव धर्मः अस्ति वा? मास्तु, अहं भवान् तु ईश्वरः, यदा ईश्वरस्य भोजनं निवेदयति तदा घण्टामणि शब्दं करणीयम्। एतदेव मम धर्मः। अहं मम धर्मस्य धर्मं त्यजतुं न शक्नोमि, कृपया क्षम्यताम् इति वदति। धर्मो रक्षति रक्षितः, स्वधर्मः सदैव अस्माभिः पालनीयः। यदि वयं धर्मं रक्षामः तर्हि धर्मः अस्मान् रक्षति। धन्यवादः।